वेदांत शिक्षा कार्यक्रमस्य चतुर्थवर्षं समाप्तम्। अधुना चतुर्थवर्षपूर्तेः अनुष्ठानं सञ्चाल्यमानं वर्तते। अहम् आनन्दितः अस्मि यदा अतिथिषु उद्बोधन कार्यालयस्य प्रधानस्य कर्तुः नाम दृष्टवान् तदा अहम् आप्लुतः अभवम्। स्वामिनः विश्वरूपानन्द महोदयेन सम्पादितं वेदांत दर्शन नामकं पुस्तकं यदा मया पठितम् अभवत् ततः तस्मिन् प्रतिष्ठाने मम प्रीतिः अस्ति। अद्य अत्र मुख्यातिथिरूपेण उपस्थितः अस्ति उद्बोधन पत्रिकायाः सम्पादकः श्रीमत् स्वामी कृष्णनाथानन्दजी महोदयः। यावता तस्य नाम श्रुतवान् आसम् तावता एव तस्य भाषणं श्रोतुं प्रतीक्षमाणः अस्मि। यदा अहं कोलकातायाम् आसम् तदा बहुवारं बागबाजारस्थम् उद्बोधन कार्यालयं गतवान् आसम्। उद्बोधन कार्यालय विषये अत्र सर्वे जानन्ति इति मन्ये। तत्परमपि अहं वदामि यत् उद्बोधन कार्यालयेन प्रकाशितं प्रत्येकं पुस्तकम् अनन्यम्। आम्, प्रत्येकं पुस्तकं यदि कोऽपि न विश्वसति तर्हि उद्बोधन कार्यालयं गच्छतु, यत् किमपि एकं पुस्तकं चिनोतु, कृत्वा गृहम् आनयतु, पठतु। तत्परं स्वयमेव अवगमिष्यति किमर्थम् उद्बोधन कार्यालये मम एतावत् प्रीतिः अस्ति। यदि धर्मं ज्ञातुकामः अस्ति तर्हि उद्बोधन कार्यालयेन प्रकाशितं पुस्तकम् अवश्यमेव पठनीयम्। अद्य तस्य प्रतिष्ठानस्य उद्बोधन पत्रिकायाः सम्पादकः श्रीमत् स्वामी कृष्णनाथानन्दजी महोदयः अत्र उपस्थितः अस्ति। महाराज, कृपया मम साष्टांगं प्रणामं गृह्णातु। अत्र विशेषातिथिरूपेण उपस्थितः अस्ति श्रीमत् स्वामी यादवात्मानन्दजी महाराजः। सभापतिपदम् अलङ्कृतवान् श्रीमत् स्वामी कृपारूपानन्दजी महाराजः। स्वागत भाषणं कृतवान् श्रीमत् स्वामी जीवानन्दजी महाराजः। यस्य परिश्रमेण निष्ठया अधुना वेदांत शिक्षा कार्यक्रमः इति प्रतिष्ठानम् अधुना बांग्लादेशे समादृतं भवति। यः गीतापाठं कृतवान्, शान्तिमन्त्रं पठितवान्, सर्वेषां हार्दिकं स्वागतं व्याहरामि। सनातन धर्मावलम्बिनां कृते संस्कृत ज्ञानम् अवश्यमेव आहरणीयम्। गीतापाठम् अवश्यमेव करणीयम्। वेदमन्त्रम् अवश्यमेव पठनीयम्। वेदांत शिक्षा कार्यक्रमेण तस्मिन् विषये पाठं कारयति। अहं तस्य प्रतिष्ठानस्य शिक्षकं सन् धन्यः अस्मि। वयं ये संस्कृतं ज्ञातुकामः सन्ति, ये गीतापाठं कर्तुम् इच्छन्ति, ते अवश्यमेव अत्र आगच्छन्तु। अवश्यमेव संस्कृतं ज्ञास्यन्ति इति अहं कामये। वयं सर्वे धनिनः भवितुमर्हन्ति। वयं सर्वे ज्ञानिनः भवितुम् अर्हामः, परन्तु वयं सुखिनः भवितुं नार्हामः। यदि वयं सुखिनः भवितुम् अर्हामः तर्हि अवश्यमेव वेदान्त दर्शन ज्ञानम् आहरणीयम् इति अहं मन्ये। तदर्थं वेदांत शिक्षा कार्यक्रमस्य उद्योगिनां सर्वेषां कृते मम हार्दिकं स्वागतं सर्वदा अस्ति। सर्वेषां कृते सर्वेषां धन्यवादं ज्ञापयित्वा उद्बोधन कार्यालय पत्रिकायाः सम्पादकस्य वचनं श्रोतुम् अहं मम भाषणं समापयामि।
धन्यवादः कृतज्ञतः च।